सोमवार विशेष शिव स्तोत्रम् नमः सर्वात्मने तुभ्यं शंकरायार्तिहारिणे रुद्राय नीलरुद्राय कर्तृदाय प्रचेतसे गतिर्न सर्वदास्माभिर्वन्द्यो देवारिमर्दनः त्वमनादिस्त्वमनादिस्त्वमनन्तश्च याक्षय प्रभुः प्रकृतिः पुरुषः साक्षात् स्रष्टा हर्ता जगद्गुरो वरो वाङ्मयो वाच्यो वाच्य वाचकवर्जितः वाच्यो मुक्त्यर्थमीशानो योगिभिर्योगवित्तमहे हृत्पुण्डरीकसुषेरेयोगिनां संस्थितः सदा वन्दिति सुरयः सन्तं परब्रह्मस्वरूपिणम् भवन्तं तत्त्वमित्याद्यं तेजुराशिं परात्परम् परमात्मानमित्याहुरस्मिन् जगति यत्प्रभो दृष्टं श्रुतं स्थितं सर्वं जायमानं जगद्गुरो अणोरल्पतरं प्राहु महतोऽपि महत्तरम् सर्वतः पाणिपादं त्वं सर्वतोऽक्षि शिरोमुखम् मा देवमनिर्देश्यं सर्वज्ञं त्वामनामयं विश्वरूपं विरूपाक्षं सदाशिवमनुत्तमम् कोटिभास्करसङ्काशं कोटिशीतांशुसन्निभं कोटिकालाग्निसङ्काशं षट्रिवंशकमणीश्वरं प्रवर्तकं जगत्यस्मिन् प्रकृते प्रपितामहम् वदन्ति वरदं देवं सर्वा वाचः स्वयं भुवः श्रुतयः श्रुतिसारं त्वां श्रुतिसारविदश्च ये।